तस्मै श्रीमन्महागणपतये नमः। सर्वमङ्गलमाङ्गल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। सर्वदा सर्वकार्येषु नास्ति केषां मङ्गलं येषां हस्तिनो भगवान् मङ्गलाय तन्नो हरः। तदैव लगना सुदिनां तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते युगं न स्मरामि। ॐ लाभातेषां जयतेषां पुरुषेषां राजन्येषां वीरस्यां भविरातोजनादनं यद्योगेशो विष्णुयत्रमागोधनधर तत्श्रीभूति दुर्वाजनितामतिर्ममां सिद्धामतोरायजना ईशान्यदेवतानां योगसेवं राम्यां समते सकलकल्याणं भावमुक्तजाते वर्गं ततं गतिमृतमामि क्षणं हरि सर्वेशाकार्यानन्तरभुवनेश्वरादेवा सन्तुलसिद्धि नमो सजनानां विशेषमादमं दुर्ये दण्डपाणिं च भैरवं वन्दे काशीवां भवानीं गणिकां भक्तमृदो महाकाय पूर्वसूर्यो समभगन् निर्विघ्नं कुर्मेव देव।